अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। पंजाब प्रदेशस्य आदमपुरे स्थितात् एयरबेस इत्यत्र सैन्यस्थात्रतः प्रधानमन्त्रिणः पाकिस्तान देशाय कठोरसन्देशः। उक्तवान् निजानुबन्धानुगुणम् आतङ्क्याक्रमणं विरुध्य प्रदास्यते प्रत्युत्तरम्। ऑपरेशन सिन्दूर इत्यभियानं साम्प्रतं भारतस्य नवा नीतिः। ऑपरेशन सिन्दूर इत्येतस्य अभियानस्य शौर्यं प्राप्नोति सुदृढं जनसमर्थनम्। भारतीय सैनिकानां शौर्यमुद्दिश्य देशे त्रिवर्ण-ध्वज यात्रायाः उत्साहः। न्यायाधीशः बी.आर. गवई इत्येषः अद्य सम्भालयेत् शीर्षन्यायालयस्य प्रधानन्यायाधीशपदभारम्। अनेकेषु बृहत्तमनिर्णयेषु सम्मिलितः न्यायाधीशः गवई इत्येषः ऐषमः नवम्बर मासस्य 23 दिनाङ्कं यावत् भविष्यति तदीयः कार्यकालः। इस्राएल देशेन गाजा स्थलस्य यूरोपीय चिकित्सालयम् आलक्ष्य कृतं वायवीयम् आक्रमणम्। न्यूनातिन्यूनम् 28 जनानां मृत्युः, अनेके च व्रणिताः जाताः। अन्ते तावत् भव्यतया समारम्भः अभवत् कान्स् इत्येषः चलच्चित्रमहोत्सवः। सत्यजीत् रे इत्येतस्य चलच्चित्रस्य अरण्येर् दिन रात्रि इत्येतस्य रिस्टोर्ड वर्जन इत्येतस्य भविष्यति विशिष्टं प्रदर्शनम्। इदानीं वार्ताः विस्तरेण। तत्र प्रथमं तावत् सूच्यते यत् प्रधानमन्त्री नरेन्द्र मोदी तत्र आदमपुर स्थिते तत्र एयरबेस गतदिने एयरबेस स्थलात् एयरबेस इत्यत्र सैन्यस्थात्रम् उपेत्य सैनिकान् मिलितवान्। प्रधानमन्त्री उक्तवान् यत् तस्य कृते साहसदृढसङ्कल्प निर्भय प्रतीकैः सैनिकैः समं समययापनम् अत्यन्तं विशिष्टानुभवत्वेन आसीत्। तत्र आदमपुर सैन्यस्थात्रे सैनिकान् सम्बोधयन् प्रधानमन्त्री नरेन्द्र मोदी कथितवान् यत् सैनिकानां पराक्रमबलेनैव अद्य ऑपरेशन सिन्दूर इत्यभियानस्य घोषः सर्वत्र प्रसरति। प्रधानमन्त्री इतोपि कथितवान् यत् सिन्दूराभियानं नैव सामान्यं सैन्याभियानं प्रत्युत भारतस्य नीति नियत निर्णायक क्षमतायाः त्रिवेणीति अस्ति। आतंक के विरुद्ध भारत की लक्ष्मण रेखा अब एकदम स्पष्ट है। अब फिर कोई टेरर अटैक हुआ तो भारत जवाब देगा, पक्का जवाब देगा। ये हमने सर्जिकल स्ट्राइक के समय देखा है, एयर स्ट्राइक के समय देखा है, और अब तो ऑपरेशन सिंदूर भारत का न्यू नॉर्मल है। तत्रैव प्रधानमन्त्री एतदपि प्रतिपादितवान् यत् पाकिस्तानस्य अध्यर्थनायाः अनन्तरं भारतेन केवलं सैन्यकार्याचरणं स्थगितमस्ति। पाकिस्तानं यदि पुनः आतंकि गतिविधीनां प्रयासं करोति चेत् तस्मै मुखभञ्जनकरं प्रत्युत्तरं प्रदास्यते। पाकिस्तान की गुहार के बाद भारत ने सिर्फ अपनी सैन्य कार्रवाई को स्थगित किया है। अगर पाकिस्तान ने फिर से आतंकी गतिविधि या सैन्य दुस्साहस दिखाया तो हम उसका मुंह तोड़ जवाब देंगे। ये जवाब अपनी शर्तों पर अपने तरीके से देंगे, और इस निर्णय की आधारशिला इसके पीछे छिपा विश्वास आप सबका धैर्य, शौर्य, साहस और सजगता है।
आपको ये हौसला, ये जुनून, ये जज्बा ऐसे ही बरकरार रखना है। हमें लगातार मुस्तैद रहना है, हमें तैयार रहना है। हमें दुश्मन को याद दिलाते रहना है, ये नया भारत है। ये भारत शांति चाहता है, लेकिन अगर मानवता पर हमला होता है तो ये भारत युद्ध के मोर्चे पर दुश्मन को मिट्टी में मिलाना भी अच्छी तरह जानता है। ऑपरेशन सिंदूर इत्यभियानस्य साफल्यम् अभिलक्ष्य अशेषे हि देशे त्रिवर्णध्वजपरा यात्रा समाचर्यते। एतस्याः यात्रायाः अद्य द्वितीयः दिवसः अस्ति। एतस्याः यात्रायाः उद्देश्यं सशस्त्रबलानि प्रति सम्मानप्रदर्शनम् इति अस्ति। एषा यात्रा ग्राम्यनगरक्षेत्रेषु व्यापकस्तरे समायोज्यते। सशस्त्रबलानां सम्माने विभिन्नाः सांस्कृतिकाः सामाजिकाश्च कार्यक्रमाः समायोज्यन्ते। अवधेयं यत् ऑपरेशन सिंदूर इत्यभियानान्तर्गतं देशस्य वीरभटैः पाकिस्तान देशस्य 9 आतङ्किस्थलानि ध्वस्तीकृतानि, शताधिकाः आतङ्किनश्च मारिताः। भारतीय सैन्यबलानाम् एतादृशम् अद्भुतं शौर्यं पराक्रमं चालक्ष्य एषा यात्रा समाचर्यते, यत्र देशवासिनः पूर्णोत्साहेन भागं भजन्तः सन्ति। अरुणाचल प्रदेशे चीनस्थ समीप सीमक्षेत्रे वालोंग इत्यत्र कैबिनेट आपके द्वार इति कार्यक्रमस्य अन्तर्गतं मुख्यमंत्री पेमा खांडू इत्यसौ त्रिवर्णध्वज परायात्रायाः नेतृत्वं कृतवान्। एषा यात्रा ऑपरेशन सिंदूर इति सैन्याभियानस्य सफलतान्तर्गतं विधीयते। एतस्यां यात्रायां मन्त्रिपरिषद् मन्त्रिणः, सैन्यवीराः, क्षेत्रस्थाः जनाः सोत्साहं भागग्रहणं कृतवन्तः। मुख्यमंत्री पेमा खांडू इत्येषः संचारतन्त्रपटले एक्स इत्यत्र समुल्लिखितवान् यत् सीमक्षेत्रेषु देशभक्तिभावनया राष्ट्रप्रेम सर्वोपरि यत्र वीरभटानां मनोबल उत्थानस्य सामूहिकसङ्कल्पः दृढीभूतः। तत्रैव ऑपरेशन सिंदूर इत्येतस्य अभियानस्य सफलतायाः अनन्तरं सशस्त्रबलानां सम्माने गोवा राज्यस्य पोरवोरिम इत्यत्र स्थले त्रिवर्णध्वजपरा यात्रा समाचरिता। भारतीय सेनां प्रति जनसमर्पणस्य एकतायाः च अद्वितीयप्रभूतत्वेन आयोजितायाम् एतस्यां यात्रायां गोवा राज्यस्य मुख्यमंत्री प्रमोद सावंत इत्येषः अथ सहस्रशः जनाः सहभागितां कृतवन्तः। अत्रान्तरे मुख्यमंत्री प्रमोद सावन्तः कथितवान् यत् गोवावासिनः देशवासिनः च प्रधानमन्त्रिणः मोदिनः सशस्त्रबलानां च समर्थनं कुर्वन्ति। देशवासिनः साम्प्रतं पाकिस्तानाधिकृतं कश्मीरं कामयन्ते। गुजरात राज्यस्य अहमदाबाद नगरे भव्य त्रिवर्णध्वजपरा यात्रा समाचरिता। एतस्यां यात्रायां गुजरातस्य मुख्यमंत्री भूपेन्द्र पटेलः सम्मिलितः। अवधेयं यत् सम्पूर्णे हि देशे एषा यात्रा वीरभटान् प्रति ऐक्यभावनायाः अभिव्यक्तीकरणाय समायोज्यते। यात्रायां शताधिकाः जनाः भागं गृहीतवन्तः। एतस्याः यात्रायाः उद्देश्यम् ऑपरेशन सिंदूर इत्यभियानस्य साफल्यम् अथ आतङ्कवादं विरुध्य देशस्य प्रतिबद्धता मुख्यतया दरीदृश्यते। एतस्यां यात्रायां देशभक्तिः, राष्ट्रियैक्यं, त्रिवर्णध्वजं प्रति सम्मानम् इत्यादयः भावनाः पूर्णतया जनेषु परिलक्ष्यन्ते। तावत् ऑपरेशन सिंदूर इत्यभियानस्य साफल्यमभिलक्ष्य शेषे हि देशे त्रिवर्णध्वजपरा यात्रा समाचर्यते। अत्र क्रमे हरियाणा प्रदेशस्य पंचकुला जनपदे अपि समाचरितायां त्रिवर्णध्वजपरा यात्रायां हरियाणा प्रदेशस्य मुख्यमंत्री नायब सिंह सैनी सम्मिलितः। मासस्यास्य 23 दिनाङ्कं यावत् समायोज्यमानायाः एतस्याः यात्रायाः माध्यमेन राष्ट्रप्रेम ऐक्यभावनया समम् आतङ्कवादं विरुध्य देशस्य प्रतिबद्धता प्रकटीक्रियते।
प्रधानमन्त्री नरेन्द्र मोदी गतदिने नवदिल्ल्यां टीबी इत्येतस्य क्षयरोगस्य उन्मूलनाय भारते प्रचाल्यमानम् अभियानमुद्दिश्य आयोजितायाः मन्त्रणायाः अध्यक्षतां कृतवान्। अत्रान्तरे प्रधानमन्त्री मोदी भारते क्षयरोगस्य उन्मूलनाय प्रवर्तमानायां रणनीतौ सद्य एव कृतानां नवाचाराणाम् अनुशंसां कृतवान्। अथ उक्तवान् यत् क्षयरोगोन्मूलनाय सद्य एव उत्थापितैः नवाचारैः रोगिणाम् उपचारः अल्पसमये तीव्रगत्या जायमानः अस्ति। प्रधानमन्त्री तावत् क्षयरोगस्य उन्मूलनाय जनभागित्वं सुदृढं कर्तुम् आहूतवान्। तत्रैव प्रधानमन्त्री क्षयरोगस्य उन्मूलनाय स्वच्छतायाः महत्त्वमपि सविशेषं प्रकाशितवान्। असम पंचायत निर्वाचनेषु राष्ट्रिय जनतांत्रिक संयुत्या उत्कृष्टं प्रदर्शनं कृतं, यत्र राज्यं राजनीतिकं प्रभुत्वं दृढीभूतम्। राष्ट्रिय जनतांत्रिक संयुत्या निर्वाचनेषु 67,300 आसनेषु 300 आसनानि विजितानि, 76% मतप्रतिशतं प्राप्तं च। एतन्निध्याय प्रधानमन्त्री नरेन्द्र मोदी राष्ट्रिय जनतांत्रिक संयुतेः विकासकार्यमुद्दिश्य स्पष्टसमर्थनाय असमवासिनः प्रति आभारं व्यक्तवान्। प्रधानमन्त्री सामाजिके सञ्जालपटले एक्स इत्यत्र लिखितवान् यत् राष्ट्रिय जनतांत्रिक संयुतेः विकासकार्याणि उद्दिश्य स्पष्टसमर्थनाय असमवासिनः प्रति आभारः। असमराज्यस्य प्रगतिं प्रवर्धयितुम् अस्माकं प्रयासाः उत्साहेन समाचर्यमाणाः सन्ति। अहं राष्ट्रिय जनतांत्रिक संयुतेः तेषां समेषां कार्यकर्तॄणाम् अनुशंसां कामये, ये हि जनानां मध्ये कार्याणि कृतवन्तः। अस्माकं विकासगतं संकल्पं प्रभावितया जनान् यावत् प्रापितवन्तः। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्। मनुज पर छाता है, पहले विवेक मर जाता है। तो वचन नहीं तूने माना, मैत्री का मूल्य न पहचाना। बोले मैं भी अब जाता हूँ, अब तुम संकल्प सुनाता हूँ। याचना नहीं अब रण होगा, जीवन जय की मरण होगा। जब नाश मनुज पर छाता है, पहले विवेक मर जाता है। हित वचन नहीं तूने माना, मैत्री का मूल्य न पहचाना। बोले मैं भी अब जाता हूँ, अंतिम संकल्प सुनाता हूँ।